भगवद्गीता द्वितीय अध्याय सांख्य श्लोक 1-60 दंपता कृपयाविष्टम अश्रुपूर्ण कुलेक्षण विशदंते इदं वाक्यम उवाच मद सूदन कृतस्वाकश्मलम इदं विश्मे समुपस्थितम अनारजिष्टम स्वर्गयम अकीर्तिकरम अर्जुन क्लब्यम समागम पार्थने तत्वयोः उपपद्यते शुद्धम हृदय दौर्बल्यम त्यक्तवतिष्ठ परंतप कथम भीष्मां शंखय द्रोणम च मधुसूदन इषु विप्रति योत्स्यामि पूजारः वरिसूदन गुरुन हत्वा हि महानुभावान् क्षयो भोक्तुं भेक्षयं पीह लोके हत्वार्थ कामासु गुरुनि एव भुञ्जि भोगान् रुधिर प्रदिग्धान् न चैद्विद्यम् अक्तरन्नो गरीयो यद्वजयम् यदिवानो जयेयुः यानेव हत्वाना दिदिविषां स्थिवसित प्रमुखिधार्तराष्ट्र कार्पण्यदोषोपहत स्वभाव पृच्छामि त्वां धर्म सम्मूढचेता यच्छ्रेष्या निशितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमां त्वां प्रपन्नम् ना ही प्रपश्यामि ममापनुद्यादि यच्चोकमुच्चषणमिन्द्रियाणाम् अवाप्य भूमावस्पत्निमृद्धं राज्यं सूराणामपि चाधिपत्यम् एव मुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योज्येति गोविन्दम् उक्त्वा तु श्रीं बभूवः तमुवाच ऋषिकेशं प्रसन्नभारतसेनयोरुभयोर्मध्ये विशदन्ते इदं वच अशोचनन् वशोचस्त्वं प्रजन्वादांश भाषसे गतासून् गतासून् सचनानुशोचन्ति पण्डिता न त्वेवाहं जातु नासं न त्वमने मे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परं देहिनो अस्मिन् यथा देहे कौमारम् यौवनं जरा तथा देहान्तरप्राप्ति धीरस्थतिर्नामुह्यते मातरस्पृशास्तु कौन्तेय शीतोष्णसुखदुःखद आगमा पायिनो नित्यास्तास्तिरेशस्व भारत यं हि न विधीयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोम्रितत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तनुस्तत्त्वदर्शिभिः येन सर्वम् इदं ततम् अविनाशी तु तद्विद्धि येन सर्वम् इदं तितं विनाशमव्ययस्यास्य न कश्चित् कर्तुम् अर्हसि अन्तवन्ते मे देहा नित्यसूक्ता शरीरिण अनाशिनो प्रमेयस्य तस्मादृदस्व भारत य एनं वेति हन्तारं यश्चैनं मन्यते देहतम् उभौतौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचि नायं भूत्वा वा न भूय नायं भूत्वा भविता वा न भूय अजो नित्यः शश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनं च अव्ययं कथं स पुरुषः पार्थकं घातति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नवानि गृह्णाति नान्यानि संयाति नरोपराणि नैनं चिद्यन्ति शस्त्राणि नैनं दहति पावकः न चैलं किलि न चैनं क्लेदन्ति आपो न शोषति मारुतः अचेतोऽयम् अधायोऽयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतः स्थानुरचलोऽयं सनातन अव्यक्तोऽयम् अचिन्तोऽयम् अविकारोऽयम् उच्यते तस्मादेवं विदित्वेनां नानुशोचितम् अर्हसि अथ चैनं नित्यजातं नित्यं वा मनसे मृतं तथापि त्वं महाबाहो नैवं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुम् अर्हसि अव्यक्त्याधीनि भूतानि अव्यक्तिमध्यानि भारत अव्यक्तिनिधिनान्येव तत्र का परिवेदन आश्चर्य वत पश्यति कश्चिदेन माचर्य वद वदति तथैव चान्यः आचार्यवच्चैन मन्यः शृणोति श्रुत्वपयन् वेदना चैव कश्चित् देहिनो अस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति देहे नित्यम् अवधोऽयं देहे सर्वस्व भारत तस्मात् सर्वाणि भूतानि ज्ञातुं शोचितुम् अर्हसि स्वधर्मं पि चावेक्ष्य न विकम्पितुम् अर्हसि धर्म्यादि युद्धाश्रयो नैतिक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारं पावृतं सुखिना क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्ति च हित्वा पापं वापस्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते वयं
समवितसे चाकीर्ति इमरणाद तिरिचे ते भयात्रणा अदुप्रंत मनसंते त्वा महारथ येषा च त्वं बहुमतो भूत्वा यस्य शीलाघवं अवाचे वादांश वदवश्यन्ति तवाहिता निन्दन्तस्त्व सामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गीयं जित्वा या भुक्ष्यसि महीं तस्मात् निश्च कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समीकृत्वा लाभालाभो जयाजयो ततो युद्धा युजसेव नैव पापं वापस्यसि एषा ते भीता शङ्काय बुद्धियोर्गे त्वमां शृणु बुद्धियो युक्ता यया पार्था कर्मबन्धं प्रहास्यसि नेहाभृकं नाशोस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन मूषकायानन्तश्च बुद्धयो व्यवसायिनां या इमां पुष्पितां वाचम् प्रवदन्ति व्यपश्चितः वेदवादर्थः पार्थः नानुदस्थितिवादिना कामात्मानः स्वर्गपरा जन्मकर्म फलप्रदां क्रियाविशेषबहुलां भोगेश्वरे गतिं प्रति भोगेश्वरे प्रसक्तानां तया पहत चेतसाम क्रिया विशेष बहुलाम भोगेश्वर प्रसक्ता नाम तया पहत चेतसाम भोगेश्वर प्रसक्ता नाम तया पहत चेतसाम व्यवसायात्मिका बुद्धिर समाधो न विधीयते त्रैगुण्य विषयावेद निस्त्रैगुण्य भवार्जुन निर्द्वंद्व नित्य सत्वस्थो निर्योग क्षेम आत्मवान यावानर्थ उदुपाने सर्वतः संप्लुतोदके तावान सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्यवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्तु कर्मणि योगस्तु कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धया सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण यवरं कर्म बुद्धियोगा धनञ्जय बुद्धो शरणमन्विच्छ कृपणः फलहेतव बुद्धियुक्तो जहाति उभेषु कृतदुष्कृत बुद्धियोगा तस्माद्योगाय योग कर्मसु कौशलम् तस्माद्योगाय युजसेव योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता ही फलं त्यक्त्वा मनीषिणा जन्म कर्म जन्म बंध विनोर्मुक्ता पदं गच्छन्ते नामयम् यदा यदा ते मोहकलिलं बुद्धिर् व्यतीतरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रति पन्ना ते स्थित प्रज्ञ निश्चला समाधावचला बुद्धिस्तदा योगं वा पश्यसि स्थित प्रज्ञ का भाषा समाधिस्तस्य केशव स्थितिः किं प्रभाषेत किमासीत व्रजेत किं प्रजहाति कामान सर्वान् पार्थ मनोगतान्
आत्मन्यवात्मना तुष्टः सिद्धप्रज्ञस्य दोच्यते दुःखेष्व नोद्विग्नमनः सुखेषु विगत सप्रेह वीतराग भयक्रोधः स्थितधीर्मुनि रुच्यते यः सर्वत्रान् विस्नेहस् तत्तत् प्राप्य शुभाशुभम्। नाभिनन्दति नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संघर्ते चायं कूर्मो अंगानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिना रसवर्जम रसोप्यस्य परम दुष्टवा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमाथीनि हरन्ति वृषभं मनः। नाउ इन दिस 60 श्लोक फ्रॉम 1 टू 60 फर्स्ट अर्जुन सेज टू कृष्ण दैट आई वोंट फाइट बिकॉज ही सीज द रीजन एंड देन ही सरेंडरिंग हिमसेल्फ अगेंस्ट कृष्ण दैट व्हाट शुड आई डू नाउ I'm confused, my intellect is not working. Then Krishna says that you are talking like a wise person, but you are mourning for which, for those which is not toward. We should not. And he says about the characteristics of the our soul that no one can destroy it. Means any by once it came into existence, it can't be destroyed by any means. It can't kill anybody, and nor it can be killed. This body is like cloth. As we change cloth, our soul changes the this body. Then he told all the qualities. Then he said the when Arjuna asked that what are the qualities of a transcendently situated sage, then Krishna says that one who is happy in the realization of the self is equal in both sorrow and delighted condition, not delighted anymore, not very delighted, not sad in any situation, remains equanimity and both, is actually called the transcendently situated. And he says that our senses are so strong that even someone is endowed with discrimination, performing self-control, even of that person's mind is bewildered by our senses. That's all.